જય સ્વામિનારાયણ। આજે આપણે બધા સત્સંગ દીક્ષાના 150 શ્લોકનું ગાન કરીશું, એ પણ સંસ્કૃતમાં। અત સત્સંગ દીક્ષા સ્વામિનારાયણ સાક્ષાદક્ષર પુરુષોત્તમઃ સર્વેભ્યઃ પરમં શાંતિમાનંદં સુખમર્પયેત। દેહોऽયં સાધनं મુક્તેન ભોગમાત્ર સાધनं दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते। लौकिको व्यवहारस्तु देहनिर्वाहहेतुकः नैव स परमं लक्ष्यम् अस्य मनुष्यजन्मनः। नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्बनं। सर्वमिदं सत्सङ्गात् लभ्यते निश्चितं जनैः। अतः सदैव सत्सङ्गः करणीयो मुमुक्षुभिः। सत्सङ्गस्य विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्सङ्गदीक्षेति सुभाषयात् विरच्यते। सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः। सत्यस्य च गुरोर्सङ्गः सच्छास्त्राणां तथैव च विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम्। कुर्वन्नेवं विधं दिव्यं सत्सङ्गं सत् सुखी जनः। दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोऽचलः। सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः। शास्त्रेऽस्मिन्नापिता स्पष्टमात्मोपासनपद्धतिः। परमात्मा परब्रह्म सहजानन्ददर्शिता। सत्सङ्गाधिकृता सर्वे सुखाधिकारिणः। सर्वेऽर्हा ब्रह्मविद्यायां नार्यश्चैव नरास्तथा। नैव न्यूनाधिकत्वं सत्सङ्गे लिङ्गभेदतः। स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः। सर्ववर्णगता सर्वा नार्यः सर्वे नरास्तथा। सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः। न न्यूनाधिकता कार्या वर्णाधारेण कर्हिचित्। त्यक्त्वा सवर्णमानं च सेवाकार्यामिह समये। जत्या नैव महान् कोऽपि नैव न्यूनस्तथा यतः। जत्या क्लेशो न कर्तव्यं सुखं सत्सङ्गमाचरेत्। सर्वेऽधिकारिणो मोक्षे गृहीणस्त्यागिनोऽपि च। न न्यूनाधिकता तत्र सर्वे भक्ता यतः प्रभोः। स्वामिनारायणेनन्यदृढपरमभक्तये गृहीत्वा आश्रयदीक्षायां मन्त्रं सत्सङ्गमाप्नुयात्। आश्रयदीक्षामन्त्रश्चैवं विदः। धन्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयः सुखी। अक्षरगुरुयोगेन स्वामिनारायणश्रयात्। आश्रयेत् सहजानन्दं हरिं ब्रह्माक्षरं तथा। गुणातीतं गुरुं प्रीत्या मुमुक्षु स्वात्ममुक्तये।